श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। ஸ்ரீ விஷ்ணு புராணம் அம்சம் 1 அத்தியாயம் 3. பிரம்மா முதலியவர்களின் ஆயுளும் காலப்பரிமாணமும். ஸ்ரீ மைத்ரேய உவாச்ச நிர்குணஸ்ய பிரமேயஸ்ய சுத்தஸ்யாப்யமலாத்மனः கதம் சர்காதி கர்த்ருத்வம் பிரம்மணோப்யுபகம்யதே. श्री पराशर उवाच शक्तयः सर्वभावानाम् अचिन्त्य ज्ञानगोचराः यदोथो ब्रह्मणस्तास्तु सर्गाध्याभावशक्तयः भवन्ति तपतां श्रेष्ठ पावकस्य यतोष्णता तन्निभोत यथा सर्गे भगवान् सम्प्रवर्तते नारायणाख्यो भगवान् ब्रह्मा लोकपितामहः उत्पन्न प्रोच्यते विद्वन् नित्यं येवोपचारतः निजेन तस्य मानेन आयुर्वर्षशतं स्मृतम् तत्पराख्यं तदत्तं च परार्थम् अभिधीयते। कालस्वरूपं विष्णोश्च यन्मयोक्तं तवानघ तेन तस्य निबोधत्वं परिमाणोपपादनम्। अन्येषां चैव जन्तूनां चरणाम् अचराश्च ये भूभूभृत्सागरादीनाम् अशेषाणां च सत्तम काष्ठा पञ्चदशाख्याता निमेषा मुनिसत्तम काष्ठा 30 कला 30 कला मुहूर्तिको विधिः तावत् संख्यैरहोरात्रं मुहूर्तैर्मानुषं स्मृतम् अहोरात्राणि तावन्ति मासपक्षद्वयात्मकः तैर्षड्भिरयनं वर्षं द्वेयने दक्षिणोत्तरे अयनं दक्षिणं रात्रिर् देवानाम् उत्तरं दिनम् दिव्यैर्वर्षसहस्रैस्तु कृतत्रेदाधिसंहितं चतुर्युगं 12 ताद्विभागं निबोध मे। चत्वारि त्रीणि द्वैचैकं कृतादिषु यथाक्रमम् दिव्याप्तानां सहस्राणि युगेष्वाहुः पुराविदः तत्प्रमाणैः शतैः सन्ध्या पूर्वा तत्राभिधीयते सन्ध्यांशश्चैव तत्तुल्यो युगस्यानन्तरो विसः सन्ध्या सन्ध्यांशयोरन्तर् यः कालो मुनिसत्तम युगाख्य सदुविज्ञेयः ऋतत्रेदादिसंहितः ऋतं त्रेता द्वापरश्च कलिश्चैव चतुर्युगम् प्रोच्यते तत्सहस्रं च ब्रह्मणो दिवसं मुने। ब्रह्मणो दिवसे ब्रह्मन् मनवस्तु 14 भवन्ति परिमाणं च तेषां कालकृतं शृणुः। सप्तर्षयः सुराशक्रो मनुस्तत्सूनवो नृपाः एककाले हि सृज्यन्ते संह्रियन्ते च पूर्ववत्। चतुर्युगानां संख्याता साधिका 170 मन्वन्तरं मनोकालः सुरादीनां च सत्तम। अष्टौषधसहस्राणि दिव्यया संख्यया स्मृतम् 55 तथात्यानि सहस्राण्यधिकानि तु 30 कोट्यस्तु सम्पूर्णाः
संख्याता संख्यया द्विज सप्तषष्टिस्तथान्यानि नियुतानि महामुने विंशतिस्तु सहस्राणि कालोऽयम् अधिकं विना मन्वन्तरस्य संख्येयं मानुषैर्वत्सरैर्द्विज चतुर्दश गुणो ह्येष कालो ब्रह्ममः स्मृतम् ब्रह्मो नैमित्तिको नाम तस्यान्ते प्रतिसञ्चरः तदा हि दह्यते सर्वं त्रैलोक्यं भूर्भुवादिकम् जनं प्रयान्ति तापार्ता महर्लोकनिवासिनः एकार्णवे तु त्रैलोक्ये तम्मा नारायणात्मकः भोगिशय्यां गतश्चेते त्रैलोक्यग्रासब्रह्मितः जनस्तैर्योगिभिर्देवश्चिन्त्यमानो च सम्भवः तत्प्रमाणां हि तां रात्रिं तदन्ते सृजते पुनः एवं तु ब्रह्मणो वर्षम् एवं वर्षशतं च यत् शतं हि तस्य वर्षाणां परमायुर्महात्मनः एकमस्य व्यतीतं तु परार्धं ब्रह्मणो नग तस्यान्ते पूर्णमहाकल्पः पाद्म इत्यभिविश्रुतः द्वितीयस्य परार्धस्य वर्तमानस्य वैद्विज वाराह इति कल्पोऽयं प्रथमः परिकीर्तितः इति श्रीविष्णुपुराणे प्रथम अंशे तृतीयोऽध्यायः सम्पूर्णम् सर्वत्र गोविन्द नाम संकीर्तनम् गोविन्द गोविन्द कवितार्किक सिंहाय कल्याण गुणशालिने श्रीमते वेंकटेशाय वेदांत गुरवे नमः श्रीमते निगमान्त महादेशिकाय नमः।